ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तर्हि किं पठितवन्तः? कस्यापि स्मरणे अस्ति ह्यस्तनदिवसे नाम गतदिवसे यत्किमपि पठितवन्तः? हरि ओम, ध्वनि गच्छति मम? आगच्छति। तर्हि किं पठितवती तद्वदतु। किमपि स्मरणे नास्ति कस्यापि? द्वितीया विभक्तेः वयम् अभ्यासं कृतवन्तः स्मः न? यथा मालिनी सम्मार्जनीं नयति, मालिनी अंकनीं नयति, तथैव मालतिका गीतां पठति, संहितां पठति। एवं प्रकारेण वयं पठितवन्तः गतदिवसे। अन्तिमरूपेण पुरतः पृष्ठतः। कः किं किं जानाति न, किं करोति, एवं प्रकारेण वयं पठितवन्तः। शीघ्रं मन्दम्। एकमेकं वाक्यं कोऽपि वदेत् तर्हि शीघ्रं मन्दम् इति। तदनन्तरं वयम् आरम्भं कुर्मः। शीघ्रं मन्दम्। कारयानं शीघ्रं चलति, द्विचक्रिका मन्दं चलति। शोभनमन्यः। शशकः शीघ्रं चलति, कच्छपः मन्दं चलति। शशकः शीघ्रं चलति, गुरुजी शीघ्रं वदति, अहं मन्दं वदामि। अस्तु, उत्तमम्। शीघ्रं मन्दम् अभवत्। यथा अत्र पश्यतु वाक्यानि। इतोपि युवकः शीघ्रं चलति, वृद्धः मन्दं चलति। शोभनम्। इदानीम् उच्चैः शनैः अथवा मन्दैः। उच्चैः शनैः। यथा सिंहः उच्चैः गर्जति, बिडालः शनैः वदति। एवं प्रकारेण कुत्र उच्चैः कुत्र शनैः इति भवति तद्वदन्तु। बालकः उच्चैः वदति, वृद्धः मन्दं वदति। बालकः उच्चैः वदति, इतोपि वर्धा का अस्ति नाम बालिका। बालिका शनैः वदति। अस्तु, चलतु। अग्रिमे उच्चैः शनैः अभवत् न? अग्रे चलामः। संख्या अपि जातमेव मन्ये। इतः एव आरम्भः करणीयः आसीत्। किञ्चित् वयं पठितवन्तः, किन्तु इतोपि एकवारं पुनः स्मरणं कारयामि। नाम युवकः, युवकस्य पृष्ठतः, यत्र पृष्ठतः, पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि, अधः, तेषां योगे षष्ठी विभक्तिः भवति न? यथा मुख्यरूपेण युवकस्य पृष्ठभागे स्थितः, युवकस्य पृष्ठतः कारयानम् अस्ति। कारयानस्य पृष्ठतः यदि पुरतः पश्यामः चेत् कारयानस्य पुरतः युवकः अस्ति। कारयानस्य पृष्ठतः गृहम् अस्ति। युवकस्य पृष्ठतः कारयानम् अस्ति, कारयानस्य पृष्ठतः गृहम् अस्ति। गृहस्य पुरतः कारयानम् अस्ति, कारयानस्य पुरतः युवकः अस्ति। ज्ञातवन्तः खलु न? यथा मम पुरतः सङ्गणकम् अस्ति, मम पृष्ठतः आसन्दः अस्ति। इदानीं वामतः दक्षिणतः रामः रामस्य
रामस्य वामतः लेफ्ट साइड बाएं, रामस्य वामतः सीता अस्ति, रामस्य वामतः सीता अस्ति, रामस्य दक्षिणतः लक्ष्मणः अस्ति, राइट साइड न, रामस्य दक्षिणतः लक्ष्मणः अस्ति। इतोपि पश्यामः क्रमशः, लक्ष्मणस्य वामतः रामः अस्ति, रामस्य वामतः सीता अस्ति न। अनन्तरम् अग्रे पश्यामः चेत् सीतायाः दक्षिणतः रामः अस्ति, रामस्य दक्षिणतः लक्ष्मणः अस्ति न। रामस्य पुरतः अंजनिः अस्ति अथवा मारुतिः अस्ति, हनुमान् अस्ति न। रामस्य पुरतः सामने, रामस्य पुरतः हनुमान् अस्ति अथवा हनुमतः पृष्ठतः रामः अस्ति। ज्ञातं? सर्वेपि ज्ञातवन्तः? हरि ओम, ध्वनि गच्छति मम? यदा अहं पृच्छामि तदा वदन्तु। अस्तु, तर्हि एकः श्लोकः अस्ति, अहं श्लोकं पठामि। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। कः पठितुम् इच्छति? श्वेता जी, श्वेता कुमारी आं महोदय। पठतु। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। भाविनी महोदय। हाँ महोदय। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। शोभनम्, उत्तमम्। अन्यः कश्चित् अपि पठितुम् इच्छति अथवा अग्रे चलामि? अहं पठितुम् इच्छामि गुरुवर्य। अस्तु, पठतु। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। शोभनम्। अस्तु, अग्रे चलामः। इदानीम् अस्ति नाम सर्वेपि तावत् सम्यक् प्रकारेण ज्ञातवन्तः। पुरतः, पृष्ठतः, वामतः, दक्षिणतः, इदानीम् उपरि, वृक्षस्य उपरि वानरः अस्ति, वृक्षस्य उपरि वानरः अस्ति। युवकस्य वृक्षस्य अधः पुरुषः अस्ति, उपरि अधः। वृक्षस्य उपरि वानरः अस्ति, वृक्षस्य अधः पुरुषः अस्ति। ज्ञातवन्तः? उपरि अधः, उपरि अधः। इदानीं ज्ञातवन्तः वयं पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि अधः। एकवारम् अहं नाम तत्र कारयामि, यदि एतेन वीडियो दृश्यते ते द्रष्टुं शक्नुवन्ति। अभ्यासं कुर्मः पुरतः एवं प्रकारेण। हस्तं सर्वेपि यदि शक्यते चेत् वीडियो उद्घाटयन्तु, अनन्तरम् एवमेव अभ्यासं कुर्वन्तु। पुरतः वदन्तु, पुरतः। मम द्वितीय यदस्ति तस्मिन् आगच्छतु। पुरतः, पृष्ठतः, पृष्ठतः, वामतः, दक्षिणतः, दक्षिणतः, उपरि, उपरि, उपरि नहीं, उपरि,
उपरि तु भवति नाम उपरि हा उपरि ग्रामे भवति उपरि अस्माकम् अवधिक्षेत्रे हा तेन माध्यमेन पूर्वं भोजननिर्माणं भवति स्म। इदानीमपि यत् बाटी निर्माणं भवति खलु तो आं गुरुजी हा तो तेन उपरि माध्यमेन एव भवति। यतः अत्र उपरि न उपरि ह्रस्व इकारः उपरि उपरि अधः उपरि अधः अधः उपरि उपरि अधः उपरि उपरि अधः उपरि उपरि अधः अस्तु तर्हि एकमेकं यथा इदानीम् अहं वाक्यं वदामि। मम पुरतः सङ्गणकम् अस्ति, मम पृष्ठतः आसन्दः अस्ति, मम वामतः द्वारम् अस्ति, मम दक्षिणतः मित्रम् अस्ति, मम उपरि छदिः अस्ति, मम अधः भूमिः अस्ति। ज्ञातवन्तः? भवतां पुरतः पृष्ठतः वामतः दक्षिणतः उपरि अधः किं किम् अस्ति तद्वदन्तु। एकम् एकं वाक्यं कः पूर्वं वदिष्यति? धर्मेश महोदय। मम उपरि वक्र दीपम् अस्ति। पूर्वं क्रमशः पुरतः पृष्ठतः वामतः दक्षिणतः तदनन्तरम् उपरि तदा अधः क्रमेण। ओके अस्तु दापु महोदय, दापु चौधरी। मम पुरतः भित्तिः अस्ति, वदतु, सम्यक् वदति। मम पुरतः चषकः अस्ति, मम पृष्ठतः भित्तिः अस्ति, मम वामतः आसन्दः अस्ति, मम दक्षिणतः पुस्तकम् अस्ति, मम उपरि दण्डदीपः अस्ति, मम अधः भूमिः। शोभनं। तत्र नाम भवन्तः किमपि वक्तुं शक्नुवन्ति, अहं तु न पश्यन् अस्मि न यत् किमस्ति किं नास्ति। यतः यत् किमपि वदन्तु, वाक्याभ्यासः भवेत् केवलं न। अस्तु धर्मेश महोदय। पूर्वं धर्मेश महोदय वदेत्, तदनन्तरं भवती हस्तमुत्थापयतु, तदा सर्वेभ्यः अवसरः दीयते। अहं पुरतः सङ्गणकम् अस्ति, पृष्ठतः मम आसन्दः अस्ति, आसन्दः अस्ति, आसन्दः अस्ति, मम दक्षिणात् लेखनी अस्ति, मम वामतः पुस्तिका अस्ति, मम उपरि वक्रदीपः अस्ति, वक्रदीपम् अस्ति, वक्रदीपः, मम अधः भूमिः अस्ति। तत्र किञ्चित् उच्चारणे भवता ध्यानं दातव्यं न। अस्ति यथा असति वदति भवान् न। अस्तु भाविनी महोदय। मम पुरतः शब्दकोशः अस्ति, मम पृष्ठतः भित्तिः अस्ति, मम वामतः तन्तुपुरुषः अस्ति, मम दक्षिणतः पुस्तकम् अस्ति, मम उपरि गोलदीपम् अस्ति, गोलदीपः, दीपः, दीपं न, दीपः, गोलदीपः, वक्रदीपः, दण्डदीपः, व्यजनं, भित्तिः, छदिः, इतोपि यत्किमपि अस्ति न। शिरस्कं, शिरस्त्राणम्। मम उपरि गोलदीपः अस्ति। अस्तु अधः मम अधः भूमिः अस्ति। अस्तु दीपक त्यागी महोदय। जी नमो नमः आचार्य।
मध्ये नमो नमः इत्यस्य मम आवश्यकता पुरतः नास्ति। क्षमा मम पुरतः मम प्रारब्ध मम पृष्ठतः मम कर्मः अस्ति प्रारब्धः किम् अस्ति? मम वामतः मम पृष्ठतः मम पुरतः मम प्रारब्ध अस्ति प्रारब्धं मम भवति। पृष्ठतः मम कर्मः अस्ति कर्म केवलं कर्म, कर्मः न कर्म, कर्म केवलं कर्म अस्ति मम वामतः अब एतत् तु पुरतः पृष्ठतः मम उक्तवान्, वामतः वामतः किं भविष्यति? आचार्य जी आपकी आवाज नहीं आती। किं मम ध्वनि नागच्छति वा? मम वाम जी कई बार आवाज अब आ गई। मम वामतः लोकेश निवास अस्ति मम दक्षिणतः श्रीनिवास निवास अस्ति मम उपरि ईश्वर अस्ति मम अधः पाताल लोक अस्ति। अस्तु शोभनम्। इदानीं पूजा सिओल् महोदय वदिष्यति। पूजा महोदय। पुरतः द्वारम् अस्ति मम पृष्ठतः पात्रम् अस्ति मम वामतः दण्डदीपः अस्ति मम दक्षिणतः पुस्तिका अस्ति मम उपरि आकाशम् अस्ति मम अधः कटः अस्ति। आकाशः। अस्तु म्यूट् करोतु दीपक महोदय, एतावत् ध्वनिः आगच्छति। इदानीम् अग्रे चलामः न? एतत् चित्रं दृष्ट्वा कः वाक्यं वक्तुं शक्नोति? शीघ्रं हस्तम् उत्थापयति। यश महोदय, भवान् न वदति। महिला मन्दिरम् अहं किञ्चित् नाम ददामि। अरविन्द महोदय। महिला पृष्ठतः मन्दिरम् अस्ति। पुनः मन्दिरः पुरतः महिला अस्ति महिला पृष्ठतः चक्रे अस्ति। अहम् उक्तवान् आसं यत् नाम तत्र षष्ठी विभक्तेः प्रयोगः भवेत्। महिलायाः पृष्ठतः मन्दिरम् अस्ति। मन्दिरस्य पुरतः महिला अस्ति। एवं प्रकारेण चलतु। इदानीं वदिष्यति राघवेन्द्र महोदय। नाम पृष्ठभागे द्विचक्रिका, त्रिचक्रिका, ट्रकयानम्। अहं सम्पूर्ण रूपेण ध्यानं दातुं समर्थः नास्मि गुरुवर। अहं कार्यव्यस्तः अस्मि। अस्तु शरद महोदय। केवलं शृणोमि। शरद महोदय। द्विचक्री पृष्ठतः ट्रकयानम् अस्ति त्रिचक्री पुरतः द्विचक्री अस्ति। अन्यः कः वदिष्यति? कौशिक महोदय। परमानंद महोदय। द्विचक्रिका पृष्ठते त्रिचक्रिका अस्ति। किञ्चित् केचन दोषाः सन्ति। प्रीति महोदय। द्विचक्रिका पृष्ठतः त्रिचक्रिका अस्ति। त्रिचक्रिका पृष्ठतः ट्रक यानम् अस्ति। यदि द्विचक्रिका नाम समस्या भवति षष्ठी विभक्तौ करणे। द्विचक्रिका यानं, त्रिचक्रिका यानं, यथा पृष्ठभागे ट्रक यानम्, इदानीं दोषाः न भविष्यति। किञ्चिदेव दोषाः अस्ति। अस्तु पूजा महोदय भवती वदतु। त्रिचक्रिकायाः पुरतः द्विचक्रिका अस्ति। द्विचक्रिकायाः पृष्ठतः चक्रिका अस्ति। शोभनम्। इतोपि पश्यतु त्रिचक्रिकायाः पुरतः पृष्ठतः वामतः दक्षिणतः न
उपरि यथा सर्वाणि अपि वाक्यानि भवितुं शक्नुवन्ति। अन्यः कः वदिष्यति पूजा महोदयां त्यक्त्वा? श्वेताजी आं महोदय। वदतु वाक्यं। द्विचक्रिकाया पृष्ठतः त्रिचक्रिका अस्ति, त्रिचक्रिकाया पुरतः द्विचक्रिका अस्ति। बस केवलं वाक्यद्वयम्। त्रिचक्रिकाया दक्षिणतः द्विचक्रिका अपि अस्ति। पर्याप्तम् अभवत्। अस्तु अहमेव वदामि। पश्यन्तु कति वाक्यानि भवितुं शक्नुवन्ति। अत्र पृष्ठभागात् यदि चलामः चेत् अथवा अग्रभागात्, नाम द्विचक्रिकायाः पृष्ठतः त्रिचक्रिका अस्ति, त्रिचक्रिकायाः पृष्ठतः ट्रक् यानम् अस्ति, ट्रक् यानस्य पुरतः त्रिचक्रिका अस्ति, त्रिचक्रिकायाः पुरतः द्विचक्रिका अस्ति, त्रिचक्रिकायाः दक्षिणतः कार्यानम् अस्ति, कार्यानस्य वामतः त्रिचक्रिका अस्ति, त्रिचक्रिकायाः दक्षिणतः भविष्यति, दक्षिणतः त्रिचक्रिकायाः दक्षिणतः द्विचक्रिका अस्ति, त्रिचक्रिकायाः वामतः कार्यानम् अस्ति। एवं प्रकारेण त्रिचक्रिकायाः अधः मार्गः अस्ति, मार्गस्य उपरि त्रिचक्रिका अस्ति, मार्गस्य उपरि द्विचक्रिका अस्ति। एवं प्रकारेण कति वाक्यानि अभवन् न? पश्यन्तु, वाक्यानि एव वाक्यानि, चिन्तनस्य आवश्यकता अस्ति केवलम्। अस्तु अग्रे चलामः। दक्षिणतः वामतः कः वदिष्यति? दिलावर जी, दिलवर जी। दिलवर महोदय न वदिष्यति। अस्तु भाविनी महोदय। गजस्य दक्षिणतः त्रिचक्रिका अस्ति, त्रिचक्रिकायाः वामतः गजः अस्ति। तत्र नाम त्रिचक्रिका अस्ति न? त्रिचक्रिका अथवा ऑटोयानम् एतदपि वक्तुं शक्नुमः। ऑटोयानं तु ऑटोयानस्य वामतः गजः अस्ति, गजस्य दक्षिणतः ऑटोयानम् अस्ति, ऑटोयानस्य दक्षिणतः स्कूटर यानम् अस्ति, स्कूटर यानस्य वामतः नाम ऑटोयानम् अस्ति। एवं प्रकारेण अथवा ऑटोयानस्य पृष्ठतः अथवा गजस्य पृष्ठतः बस् यानम् अस्ति, बस् यानस्य पुरतः गजः अस्ति अथवा ऑटोयानम् अस्ति, स्कूटर यानम् अस्ति। एव वाक्यानि एव वाक्यानि। इदानीं धर्मेश महोदय वदिष्यति। शङ्करस्य दक्षिणतः हनुमन्त अस्ति, हनुमान्, शङ्करस्य हनुमान् अस्ति, शङ्करस्य वामतः रामः अस्ति। एतावदेव केवलं? दीपक त्यागी महोदय। जी आचार्य, वदतु वाक्यं। जी, श्री शंकर जी दक्षिणतः श्री शंकर हनुमान जी जी अस्ति। श्री शंकर जी संस्कृते न भवति। जी हाँ, तो आचार्य जी केवल शंकर कहूँ? हाँ, शंकर दक्षिणतः हनुमान अस्ति। शंकर किमर्थं वदिष्यति? शंकर तु संस्कृते अपि शंकर अपि संस्कृते नास्ति, शंकरः भवति। अत्र उपरि अधः दक्षिणतः वामतः इत्येतेषां प्रयोगः भवति चेत् षष्ठी विभक्तेः प्रयोगः भवति। तर्हि शंकरस्य पूर्वं ध्यानं न दत्तवान् महोदयः उक्तवान् आसीत् न? यः कोऽपि वदति ध्यानं ददातु, त्रुटिपूर्णं वदिष्यति चेत् अहं बोधयिष्यामि। अहं न किमपि उक्तवान् इत्युक्ते सः सम्यक् उक्तवान् इति जानन्तु। अत्र पश्यन्तु, हनुमान्, पश्यन्तु अहमेव वदामि। हनुमान् हनुमतः वामतः शङ्करः अस्ति अथवा शिवः अस्ति, शिवस्य
वामतः श्रीरामः अस्ति, श्रीरामस्य दक्षिणतः शिवः अस्ति अथवा शम्भुः अस्ति, शिवस्य दक्षिणतः हनुमान् अस्ति न। अस्तु अग्रे चलामः। जी इदानीं नाम वदिष्यति दापु महोदय। दापुजी शीघ्रं वदतु वाक्यम्। शिवस्य वामतः गणेशः अस्ति, गणेशस्य दक्षिणतः शिवः अस्ति। शोभनम्। अत्र तु बहु किमपि लिखितम् अस्ति तदपि इदानीं वदिष्यति नाम कः न उक्तवान्, जीवनलाल महोदय बहुकालं यावत् भवान् न उक्तवान्, वदतु। जीवनलाल पटेल महोदय, प्रीति महोदय। महिला उपरि घट अस्ति। भवती ध्यानं न ददाति इत्युक्ते महिला उपरि कथं भविष्यति? महिलायाः वदतु वाक्यम्। महिलायाः उपरि घट अस्ति, महिलायाः पृष्ठतः भवन अस्ति, भवनम् अस्ति, मन्दिरम् अस्ति, पर्वतः अस्ति। भवनम् अस्ति, महिलायाः वामतः पुरुषः अस्ति, वामतः पुरुष अस्ति, महिलायाः दक्षिणतः किम् अस्ति? दक्षिण वृक्षः अस्ति। वृक्षाः सन्ति, महिलायाः दक्षिणतः वृक्षाः सन्ति। अस्तु शोभनम्, उत्तमम्। अग्रिमे वदिष्यति नाम अग्रिमं वाक्यं संजीव मिश्र महोदय। बहुकालं यावत् न उक्तवान् भवान् अपि। संजीव महोदय। क्षमा गुरुदेव, नहीं बोल पाऊंगा। अरे प्रयासं करोतु, किमर्थं नहीं बोल पाएंगे? अत्र एवं न, भवान् अशुद्धमेव वदतु, किन्तु वदतु। अत्र तदर्थं तु अहम् अस्मि। बालकः पिता अथवा युवकः कस्य उपरि कः अस्ति? पिता उपरि पिता मास्तु, युवकः युवकस्य पिता वदति चेत् पितुः, यदि पिता वदति चेत् पितुः अस्ति। पितुः उपरि बालकः अस्ति, बालकः अधः बालकस्य, सब में षष्ठी विभक्ति लगाना है। ऊपरी, अधः, वामतः, दक्षिणतः, पुरतः, पृष्ठतः, इन सब के योग में षष्ठी विभक्ति का योग होगा, जिसके पीछे आगे पीछे दाएं बाएं ऊपर नीचे जो भी होंगे उसमें ना। तो बालकः बालकस्य अथवा बालः बालस्य, बालकस्य अधः युवकः अस्ति अथवा पुरुषः अस्ति, पिता अस्ति न। अस्तु चलामः अग्रे। एतत् सर्वमपि मन्ये जातमेव, तावत् भवन्तः कर्तुं शक्नुवन्ति न। इदानीम् अग्रे चलामः। दीपक त्यागी महोदय किमपि वक्तुम् इच्छति वा? नहीं, कुछ नहीं आता जी, कुछ नहीं। अस्तु। गृहं गृहतः, गृहं गृहतः, बालकः गृहतः, विद्यालयः विद्यालयम्, बालकः गृहतः विद्यालयं गच्छति, विद्यालयतः सङ्गणककक्षां गच्छति, सङ्गणककक्षातः उद्यानं गच्छति, उद्यानतः मन्दिरं गच्छति, मन्दिरतः आगच्छति, गृहम् आगच्छति। अग्रे पश्यामः। अहमेव अस्मि। अस्तु। गोपालः गृहतः अथवा वाराणसीतः, गृहतः न वदति चेत् वाराणसीतः,
गोपालः वाराणसीतः प्रयागं गच्छति। अत्र पश्यन्तु, प्रयागं न द्वितीया विभक्ति एकवचन हो जाएगा। यत्र गच्छति तत्र द्वितीया, यतः गच्छति तत्र पंचमी ना। वाराणसीतः, जहां से जाएंगे वहां तः तसिल प्रत्यय का प्रयोग कर देंगे। वाराणसीतः प्रयागं गच्छति, प्रयागतः हरिद्वारं गच्छति, हरिद्वारतः ऋषिकेशं गच्छति, ऋषिकेशतः बद्रीनाथं गच्छति, बद्रीनाथतः वृंदावनं गच्छति, वृंदावनतः अयोध्यां गच्छति, अयोध्यातः वाराणसीम् आगच्छति न। कापि समस्या नास्ति। अग्रे अग्रे पश्यामः तदा न। अभ्यास अत्र पश्यन्तु। मोहन नाम मातुलः, मातुलः मथुरातः आगच्छति, मथुरा मथुरातः। मातुलः कुतः आगच्छति? मातुलः मथुरा आगच्छति। इदानीम् एकमेकं वाक्यं प्रायः पश्यामः न। यथा मातुलः पाकशालां गच्छति, पाकशालातः विद्यालयं गच्छति, विद्यालयतः गृहं गच्छति, गृहतः पुरीं गच्छति, पुरीतः काशीं गच्छति, काशीतः पाठशालां गच्छति, पाठशालातः नदीं गच्छति, नदीतः वनं गच्छति, वनतः पाठशालाम् आगच्छति अथवा गृहम् आगच्छति। इदानीम् एवमेव तीर्थस्थलानां नामानि जानन्ति एव भवन्तः। तर्हि कुत्र कुत्र भ्रमितुं गमिष्यन्ति भवन्तः एकमेकं वाक्यं वदन्तु। यथा अहं प्रयागतः काशीं गच्छामि, काशीतः हरिद्वारं गच्छामि, हरिद्वारतः नैनीतालं गच्छामि, नैनीतालतः जम्मूं गच्छामि, जम्मूतः कन्याकुमारीं गच्छामि, कन्याकुमारीतः बंगलुरुनगरं गच्छामि, बंगलुरुनगरतः दिल्लीं गच्छामि। एवं प्रकारेण कुत्र कुत्र भवन्तः गन्तुम् इच्छन्ति, भ्रमितुम् इच्छन्ति तद् वदन्तु। कः वदिष्यति? उत्साहः नास्ति कस्यापि। एवं भवेत् यद् अहम् उक्तवान् तदा झटिति एव शीघ्रं हस्तम् उत्थापयेत् कोऽपि। अहं वदिष्यामि वाक्यं। कहाँ कहाँ आप जाएंगे? अहं वदिष्यामि। पुण्यनगरीतः नागपुरे गच्छामि, नागपुरं नागपुरं गच्छामि। पुण्यनगरीतः नागपुरं गच्छति, पुनः नागपुरतः गोवा गच्छामि, गोवा नगरम ना। अब क्या है कि गोवाम गोवाम बोलेंगे तो थोड़ा अच्छा नहीं, तो गोवा नगरम कह देंगे या गोवा राज्यम वास्तु इतोपि। हाँ, ये भी बता सकते हैं राजधानी जाना है तो किसी किसी की राजधानी ना लखनऊ गच्छामि, लखनऊ नगरम गच्छामि, लखनऊतः पटना नगरम गच्छामि, पटना नगरतः भोपालं गच्छामि, भोपालतः एवं प्रकारेण अहमदाबाद नगरं गच्छामि, जयपुरम् इत्युक्ते नाम अथवा प्रदेशं गन्तुमिच्छति चेत् अहम् उत्तरप्रदेशतः मध्यप्रदेशं गच्छामि, मध्यप्रदेशतः बिहारं गच्छामि, बिहारतः झारखण्डं गच्छामि, झारखण्डतः कुत्र कुत्र एवमेव। अस्तु, भाविनी महोदय वदिष्यति। सॉरी गो। एक शंका थी, बाद में पूछ लेंगे। भाविनी जी प्लीज। अहं जयपुरं गच्छामि, अहं जयपुरतः पुष्करं गच्छामि, अहं पुष्करतः जयपुरं पुनः गच्छामि, अहं जयपुरतः लखनऊ नगरम् आगच्छामि। अस्तु, शोभनम्। तर्हि नाम किन्तु बारं बारं तत्र मध्ये मध्ये अहम् इत्यस्य आवश्यकता नास्ति। एकवारम् उक्तवती चेत् पुनः अहं गच्छामि तावत् आवश्यकता नास्ति। हाँ, दीपक त्यागी महोदय, भवान् कुत्र गन्तुम् इच्छति वदतु। भवान् विद्यालयत गृहं गच्छति, गोपाल
पाठशालातः गृहं गच्छति। मोहन मोहनः काशीत पुरी गच्छति। पुरीं गच्छति। पुरीं गच्छति। नरेंद्र मोदी अहमदाबादतः दिल्लीम् आगच्छति। शोभनम्, उत्तमम्। इदानीं वदिष्यति अन्यः कः? कश्चित् वक्तुम् इच्छति? अरविंद महोदय, अरविंद महोदय, आप कहाँ से कहाँ तक जाएंगे? हाँ, बसयानं, सम्यक् वदतु। बसयानं पुरीतः काशीं गच्छति, काशीतः प्रयागराजं गच्छति, प्रयागराजतः दिल्लीं गच्छति। दिल्ली को कैसे बोलेंगे सर? दिल्ली तो दिल्ली में अथवा दिल्ली नगरम, प्रयागराजतः दिल्ली नगरं गच्छति अथवा दिल्लीं गच्छति। दिल्ली नगरं योजयति चेत् इतोपि समीचीनं भवति। दिल्लीतः अथवा दिल्ली नगरतः पुरीम् आगच्छति, न पुरीं पुनः आगच्छति। जहाँ चली है वहां तो फिर से पहुंचेगी ना। अस्तु, अग्रे चलामः। इदानीं पश्यामः। वृक्षं फलं वृक्षः वृक्षतः अथवा वृक्षात्। अत्र पंचमी विभक्ति यत् किमपि पतनं भवति, अलगाव भवति, न तस्मात् भिन्नता भवति, तत्र पंचमी विभक्तेः प्रयोगः भवति। कथं? फलं वृक्षात् पतति। वृक्षः वृक्षात्, फलं वृक्षात् पतति। फलं कुतः पतति? फलं वृक्षात् पतति। अत्र नाम यदि सरल रूपेण पश्यामः चेत् वृक्षतः वृक्षतः, तदा प्रश्नः भवति कुतः। किन्तु यदि नाम वृक्षात् भवति तदा एकः इतोपि भवितुं शक्नोति, कस्मात्। फलं कस्मात् पतति? फलं कस्मात् पतति? वृक्षात् पतति। फलं वृक्षात् पतति। आम्, नाम आरम्भकाले कुतः अथवा वृक्षतः तसिल् प्रत्ययं योजयित्वा वृक्षतः एवं कर्तुं शक्नुमः। किन्तु तदनन्तरं यदा भाषायां प्रौढता आगच्छति अथवा इतोपि ज्ञानम् अभवत् वृक्षतः, तदा वृक्षात्, फलं वृक्षात् पतति। फलं कस्मात् पतति? फलं वृक्षात् पतति। हाँ, पुस्तकं स्यूतः पतति। पुस्तकं कस्मात् पतति? स्यूतात् पतति। अत्र नाम केवलं पुल्लिङ्गस्य कस्मादपि बहु ध्वनिः आगच्छति। कः अस्ति न जाने। परमानंद महोदय बहिः अस्ति वा कुत्रापि भवान्? यः बहिः भवेत् पुस्तकं स्यूतात् पतति। पुस्तकं स्यूतात् पतति। अहं नाम उच्चारयामि न। कौशिक महोदय, जलं कस्मात् पतति? जलं मेघात् पतति। अस्तु, म्यूट् भवति, भवान् बहिः अस्ति। हरिओम, एक बार कहने पर म्यूट हो जाया करें कृपया। कौशिक महोदय, यदि आप कोई भी बाहर हैं, अनावश्यक ध्वनि आ रही है तो बोलिए नहीं, या तो बोलिए तो आप साक्षात बोल करके तुरंत म्यूट भवन्तु। जलम मेघ, ये वाला फिर से बताइए सर। मेघः मेघात्, पतति। जलं मेघात् पतति। मेघ मेघात्,
अत्र केवलं नाम पुल्लिङ्ग परिवर्तनम् अस्ति पुल्लिङ्गशब्दानां वृक्षः वृक्षात् स्यूतः स्यूतात् मेघः मेघात् न मुखं मुखात् नपुंसकलिङ्गेऽपि तथैव यथा पुल्लिङ्गे तथैव नपुंसकलिङ्गेऽपि तृतीयातः आरभ्य तर्हि दन्तः मुखं पतति दीपक महोदय जी आचार्य जी दन्तः मुखात् पतति दन्तः कस्मात् पतति मुखात् पतति दन्तः मुखात् पतति पात्रं हस्तः पतति पात्रम् इदानीं वदिष्यति प्रीति महोदय पात्रं कस्मात् पतति पात्रं हस्तात् पतति पात्रं हस्तात् पतति अस्तु शोभनम् इदानीं वदिष्यति अरविन्द महोदय अग्रे न पूर्वं बोधयामि यदा यत्र नाम हस्ते मुझे हस्ते हस्तात् में क्या डिफरेंस है? हस्ते मतलब हाथ में हस्तात् हाथ से ठीक अलगाव जब होगा तो पंचमी विभक्ति का प्रयोग होता है हाथ में कुछ रखे हैं मान लीजिए घटी है पहने हैं घड़ी ना घटी हस्तात् पतति घड़ी हाथ से गिरती है तदैव यदि हस्ते अस्ति घटी हस्ते अस्ति घड़ी हाथ में है न तदा हस्ते अस्ति अन्तः अस्ति चेत् न अन्तः उपरि यत्किमपि अस्ति तत्र घड़ी पहने हैं या रखे हैं हाथ में तो वहां पर हस्ते वही जब गिर गई तो हस्तात् पतति अत्र नाम पेटिका पेटिकायाः एक बार हम बोधयामि पेटिका पेटिका वदन्तु पेटिका पेटिकायाः पेटिका पेटिकायाः वाटिका वाटिकायाः द्रोणी पुरी पुरी पुर्याः पुरी पुर्यायाः नहीं पुर्याः पुर्याः काशी नाम स्त्रीलिंगे प्रायशः नाम पंचमी विभक्तौ षष्ठी विभक्तौ च समानमेव रूपं भवति न यथा बालिका तर्हि पंचमी षष्ठौ द्वे तत्र स्थानद्वयेपि बालिकायाः बालिकायाः तथैव अत्र पेटिकायाः वाटिकायाः द्रोण्याः पुर्याः काश्याः तर्हि इदानीं नाम वदिष्यति वाक्यं वस्त्रं पेटिका स्वीकरोति श्वेताजी वदतु वस्त्रं पेटिकाया स्वीकरोति अथवा द्वितीयम् एकं वाक्यम् इतोपि किं भवितुं शक्नोति एकं सरलं वाक्यं किं भवितुं शक्नोति कोऽपि वदेत् एक और इसके अलावा सरल वाक्य कौन सा हो सकता है दापू महोदय भवती वदतु पुष्पं वाटिकाया करोति अहं किं वदामि भवती न अवगच्छति शरद महोदय भवान् वस्त्रं पेटिकायां स्वीकरोति पेटिकायां कथं स्वीकरोति पेटिकायां स्थापयति वस्त्रं पेटिकायां स्थापयति वस्त्रं पेटिकायाः स्वीकरोति स्थापयति मतलब सप्तमी पेटिका में रखते हैं वहां से ले रहे हैं अलग कर रहे हैं ना कहीं स्थापित करेंगे देंगे तो वहां सप्तमी ना आधारे किंतु नाम यदि स्वीकुर्मः अलगाव होगा तो वहां पंचमी वस्त्रम पेटिकायाः स्वीकरोति मैं वो ये बोल रहा था सरल ढंग एक ये है पेटिका तः तः जोड़ दीजिए तहसील प्रत्यय वस्त्रम पेटिकातः स्वीकरोति वस्त्रम पुष्पम वाटिकातः स्वीकरोति एवं प्रकारेण जलम द्रोणीतः आगच्छति एकदम सरल वाक्य है ठीक बाकी बट ये सरल नहीं है ना सर
मतलब प्रीपोजिशन के हिसाब से अगर वो रूल अगर हम देखते हैं हाँ तो पेटिका से हाँ वस्त्र गिर गए, हाँ या हाँ पेटिका के अंदर से गिर गए ये बोलने की जगह पेटिका से गिर गए ऐसा बोल सकते हैं क्या? पेटिका से तो क्यों नहीं बोल सकते, पेटिका से लेता है तो इसमें अंतर क्या है, वही तो है। पेटिका से वस्त्र गिर गए या ले रहा है तो पेटिका से अलग हो रही है ना, पेटी से, बॉक्स से ना। अच्छा पुष्प है, वाटिका है, तो वाटिका से तोड़ ले रहे हैं तो अलग कर रहे हैं ना, उसको अलगाव हो रहा है। तो पुष्पम वाटिकायाः अथवा वाटिकातः स्वीकरोति, सरल ढंग के है, चाहे जहां भी जिस भी है। फलम है तो फलतः, वृक्षम वृक्षः वृक्षतः, वाटिका वाटिकातः, द्रोणी द्रोणीतः, एकदम सरल है। लेकिन मूल रूप से हमको जो प्रमुख पंचमी विभक्ति में उसको बोलना है, उसके लिए यहाँ पर पुल्लिंग में तो समझ में आ जाएगा, वहां पर आत्र जुड़ जाता है, जैसे वृक्षः वृक्षात्, इतोपि नाम तथैव स्त्रीलिंगे भी भवति ना, स्यूतः स्यूतात्, मेघः मेघात्, हस्तः हस्तात्, मुखम मुखात्। किंतु स्त्रीलिंग में थोड़ा सा परिवर्तन होता है, जैसे पेटिका पेटिकायाः, वाटिका वाटिकायाः, राधा राधायाः, गीता गीतायाः ना, द्रोणी द्रोण्याः, पुरी पुर्याः, काशी काश्याः, वाराणसी वाराणस्याः, एवं प्रकारेण परिवर्तनं भवति। तर्हि जलम द्रोण्याः आगच्छति अथवा द्रोणीतः आगच्छति, इस प्रकार से ये होगा। इदानीम् अग्रे चलामः। अहम अत्र अस्मि, अहम इतः तत्र गच्छामि न, अहम इतः तत्र गच्छामि, इतः मतलब यहां से, ततः मतलब वहां से, अत्र इतः, ठीक। अहम अत्र अस्मि, अहम इतः तत्र गच्छामि, अहम इतः कुत्र गच्छामि, अहम कुतः, अथवा द्वितीयं, हाँ द्वितीय अथवा द्वितीय प्रश्न, अहम कुतः तत्र गच्छामि, अहम इतः तत्र गच्छामि न, इतः तत्र गच्छामि, तत्र अब वहां से, तो ततः, अहम ततः, अथवा चिन्तयतु अहम मंदिरं गतवान्, सरलं वाक्यं न, अथवा इयमस्ति भाविनी महोदया, चिन्तयतु न, भाविनी महोदया अस्ति, भाविनी महोदया अत्र अस्ति, भाविनी महोदया इतः मंदिरं गच्छति, तत्र गच्छति न, तत्र कुत्र, मंदिरं, भाविनी महोदया तत्र गच्छति, भाविनी महोदया कुत्र गच्छति, कुतः तत्र गच्छति, वदन्तु। मतलब भाविनी महोदया इतः, इतः यहाँ से वहां जाती हैं, इतः तत्र गच्छति, ततः अत्र आगच्छति, कुतः अत्र आगच्छति, ततः अत्र आगच्छति, ततः अत्र आगच्छति, शोभनम्। अस्तु, इदानीम् अग्रे इतोपि सम्यक् प्रकारेण पश्यामः। केवलम् अत्र बता दीजिए एक बार। अत्र मतलब यहाँ, तत्र वहाँ, एतत् सर्वं तु वयं पठितवन्तः पूर्वमेव, अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र न, तो इतः, अत्र मतलब आचार्य जी थोड़ा सा इसका प्रैक्टिस करवा दीजिए, अत्र तत्र इतः ततः कुत्रः कुतः, थोड़ा सा इसके लिए समझ दीजिए। अस्तु अस्तु, इसको एक बार रिपीट कर दीजिए। अस्तु अस्तु, अहं करोमि। नाम इतः, अत्र पश्यन्तु, अहम गृह अत्र अस्मि, मैं यहाँ हूँ, ठीक। अहम इतः मंदिरं गच्छामि, अहम कुतः मंदिरं गच्छामि, अहम इतः मंदिरं गच्छामि, अहम यहाँ से मंदिर जाना, हाँ, अहम तस्य अपेक्षया अहं प्रथमपुरुषे करोमि चेत् इतोपि सम्यक् अवगमनं भविष्यति न। पश्यतु, अत्र अस्ति श्वेता जी,
न श्वेता अत्र अस्ति। श्वेता कुत्र अस्ति? श्वेता कुत्र अस्ति? श्वेता अत्र अस्ति। श्वेता अत्र अस्ति न। श्वेता अत्र अस्ति। श्वेता इतः मंदिरं गच्छति। श्वेता कुतः मंदिरं गच्छति? श्वेता अथवा श्वेता गच्छति। शोभनम्। अथवा श्वेता इतः तत्र गच्छति। श्वेता इतः कुतः तत्र गच्छति? तत्र गच्छति। तत्र गच्छति ना। श्वेता तत्र, अब तत्र मतलब वहां, अब वहां से आना है। श्वेता ततः अत्र आगच्छति। श्वेता ततः अत्र आगच्छति। श्वेता कुतः अत्र आगच्छति? ततः अत्र आगच्छति। श्वेता ततः अत्र आगच्छति। तर्हि नाम इतोपि अभ्यासं चिन्तयतु। काशीं गतवान् न? रमेशः इतः काशीं गतवान्। इतः ततः, ततः मतलब कहाँ से? काशीतः। ततः अत्र आगतवान्। मित्रम् इतः विद्यालयं गच्छति। अब विद्यालय था, फिर जब विद्यालय में बता दिए तो बताने की बार बार आवश्यकता नहीं है। विद्यालय तः गच्छति। ततः ततः गृहम् अथवा प्रकोष्ठम् आगच्छति। ज्ञातवन्तः सर्वेपि? अस्तु। इदानीं नाम अन्तः बहिः। अन्तः योगे षष्ठी, गृहस्य अन्तः, प्रकोष्ठस्य अन्तः, एवं प्रकारेण तत्र षष्ठी विभक्तेः प्रयोगः भवति। किन्तु यत्र बहिः, बहिः स्थाने पंचमी विभक्तेः प्रयोगः न। यथा गृहात् बहिः, मन्दिरात् बहिः, प्रकोष्ठात् बहिः, नगरात् बहिः, एवं प्रकारेण न। कथम् इति वयं प्रयोगं पश्यामः। अत्र पश्यन्तु, अन्तः बहिः दृश्यते सम्यक् प्रकारेण न? हरि ओम, ध्वनि गच्छति? बहिः इत्युक्ते बाहर, अन्तः अंदर न। तो अन्तः योगे षष्ठी विभक्ति ही, अन्तः के योग में षष्ठी विभक्ति का प्रयोग होता है और बहिः के योग में पंचमी विभक्ति का प्रयोग होता है। अभी पंचमी षष्ठी हम लोग पढ़ चुके हैं ना, उसी का थोड़ा सा और आगे। तो अन्तः योगे षष्ठी लिखन्तु। हाँ, तत्र यः टिप्पणी पुस्तिकां यदि स्थाप्य उपविष्टवान् अस्ति चेत् लिखन्तु। अन्तः योगे षष्ठी, बहिः योगे पंचमी। पश्यामः कथं। गृहं न, तो गृहस्य, गृहस्य अन्तः। अब यहाँ घर है ना, घर के अंदर और घर के बाहर, घर के अंदर और घर से बाहर न, घर से बाहर। तो गृहात् बहिः, गृहस्य न, घर के अंदर और घर से बाहर, ये होगा सही। घर के अंदर अतः गृहस्य अन्तः, घर से बाहर गृहात् बहिः न। तो गृहस्य अन्तः दन्तकूर्चः अस्ति, गृहस्य अन्तः वाहनम् अस्ति, गृहस्य बहिः पत्रिका अस्ति, गृहस्य बहिः पत्रिका अस्ति। इतोपि किं किम् अस्ति न? गृहस्य बहिः, क्षम्यतां, गृहस्य बहिः नहीं, गृहात् बहिः, गृहात् बहिः पत्रिका अस्ति, गृहात् बहिः मापिका अस्ति, गृहस्य अन्तः संदंशिका अस्ति। क्या क्या घर से अंदर है और क्या क्या घर से बाहर है? एकमेकं वाक्यं वदन्तु। यथा गृहस्य अन्तः दण्डदीपः अस्ति। महोदय, मापिका किं भवति? मापिका पटरी। दीपक महोदय,
गृहस्थ बहिः गृहस्य अन्तः दन्तः कूर्च अस्ति गृहात् बहिः मापिका अस्ति गृहात् बहिः मार्ग अस्ति गृहस्य अन्तः पत्नी अस्ति वाह शोभनम् उत्तमम् गृहस्य नवीनं वाक्यम् एवमेव रचयन्तु पूजा महोदया गृहस्य अन्तः माता अस्ति गृहात् बहिः आपणम् अस्ति आपणः अस्ति अस्तु यश महोदय गृहात् बहिः वृक्ष अस्ति गृहात् गृहम् अन्तः गृहस्य अन्तः जल अस्ति गृहस्य अन्तः पाकशाला अस्ति गृहस्य अन्तः पाकशाला अस्ति शोभनम् आशीष शुक्ला महोदय बाकी जो बोलने म्यूट कर दिया करें कृपया आशीष महोदय अस्तु भाविनी दुबे महोदया मे ध्वनि न गच्छति वा आं महोदय वदतु आं महोदय वदामि गृहस्य अन्तः पाकशाला नहीं तो हो चुका है गृहस्य अन्तः विचारयामि महोदय गृहस्य अन्तः अरे भ्राता अस्ति भवतः भ्राता गणेशः अस्ति गृहस्य अन्तः भ्राता अस्ति गृहात् बहिः कारयानम् अस्ति शोभनम् दीपक त्यागी महोदय जी आचार्य जी अच्छा भवान् तु उक्तवान् न त्यजतु भवान् उक्तवान् आसीत् न दापु चौधरी महोदय गृहस्य अन्ते कूपी अस्ति कूप्या अन्ते जलम् अस्ति गृहस्य बाह्य वृक्षः अस्ति वृक्षस्य उपरि फलम् अस्ति वृक्षस्य उपरि फलम् अस्ति अस्तु पर्याप्तं धर्मेश महोदय गृहस्य अन्तः यन्त्रम् अस्ति गृहात् बहिः वाहनम् अस्ति पूजा महोदया पूजा सियोल परमानंद शर्मा महोदय गृहस्य अन्तः टिप्पणी पुस्तिका अस्ति टिप्पणी पुस्तिकायाः अन्तः लेखनी अस्ति गृहात् बहिः चिकित्सालयः अस्ति केवलम् एकमेव वाक्यम् एकं गृहस्य अन्तः अथवा नाम कोई आवश्यक नहीं कि सब घर के अंदर घर के अंदर और घर से बाहर ही हो ना और कहीं से भी जोड़ सकते हैं परमानंद महोदय शीघ्रं वदन्तु गृहस्य अन्तः भगिनी अस्ति गृहस्य अन्तः माता अस्ति गृहस्य बहिः भ्राता अस्ति गृहात् बहिः भ्राता अस्ति गृहात् बहिः केवल एक वाक्य अन्तः का एक वाक्य बहिः बहुत वाक्य न बोले अन्य के लिए भी समय दीजिए जीवनलाल महोदय कौशिक खांडेकर महोदय Adios, amigo. Powering off. अस्तु नाम प्राञ्जलि महोदया महोदय वाक्य गृहस्य अन्तः समाप्तिः अस्ति गृहात् बहिः पथिकाः सन्ति गृहात् बहिः पथिकाः सन्ति उत्तमं प्रीति जायसवाल महोदया गृहस्य अन्तः आसन्दः अस्ति गृहात् बहिः द्विचक्रिका अस्ति अस्तु राघवेंद्र महोदय
राघवेंद्र महोदय अस्तु। श्वेता जी। आं महोदय। कूप्या अन्तः अनेके बालाः सन्ति, कूप्या बहिः अनेकानि वृक्षाणि सन्ति। कूपी के अंदर बालक है? कथम किम वदति? पुनः वदतु। हाँ। गृहस्य अन्तः अनेके बालाः सन्ति, गृहस्य बहिः अनेकानि वृक्षाणि सन्ति। एतावत् श्रुतवती नाम तदापि ज्ञानं बुद्धौ न आगतम्। ध्यानेन न शृणोति। ये गृह कार्यं कुर्वन्ति गृहम् उपविश्य, इसीलिए कहते हैं वीडियो खोले रहेंगे तो हाँ, इसीलिए तो कह रहे हैं ना, वीडियो खुला रहेगा तब नैतिक जिम्मेदारी बन जाती है कि पढ़ना ही है। वीडियो बंद है तो साहब आपस में बातचीत, हाँ क्या चल रहा है, पढ़ाई चल रही है, कोई बुला रहा है तब उनसे बात भी करने लगेंगे, चले जाएंगे, सारा काम याद आ जाएगा उस समय, पढ़ाई के समय। पढ़ाई के बाद सब भूल जाता है ना। तो इसीलिए वीडियो खोलने पर, इसीलिए बोलता हूँ वीडियो उद्घाटित करके, मेरा तो काम बोलना, लगातार बोलना है, तो मैं कुछ कर भी नहीं सकता चाह कर भी ना। लेकिन आप लोग तो आराम से चाहे जो करिए, घूमिए टहलिए, गांव में है जो गांव में घूमे, किसी शहर में है तो कुछ सामान लाना है, चले गए म्यूट करके, क्या मतलब है। न वदिष्यामि अथवा वदिष्यति चेत ध्यानं न ददाति चेत अशुद्धमेव वदिष्यति, यथा श्वेता महोदय उक्तवती ना। यस तिवारी महोदय। जी गुरु। वदतु एकं वाक्यम्, एकमेकम्। अन्तः बहिः। गृहं बहिः औषधालयः अस्ति। पुनः वदतु, पुनः एक बार फिर से वाक्यम। गृह बहिः गृह बहिः औषधालयः अस्ति। गृहात् बहिः, गृहात् बहिः, गृहात् बहिः औषधालयः अस्ति। गृहस्य अन्तः वेदशाला अस्ति। अस्तु। नाम जब अगर हम लोग कॉपी पेन लेकर के बैठेंगे तो त्रुटि नहीं होगी, क्योंकि लिख लेंगे तो थोड़ा सा संशय हुआ तुरंत देख लेंगे, और जब कॉपी पेन नहीं रहेगी तब तो त्रुटि फिर होगी ही ना। परिणाम समयः अधिकः जातः, वयं शांति मंत्रम् उक्त्वा विरमामः, तदनन्तरं यदि कस्यापि कश्चित् प्रश्नः कस्यचित् तर्हि तत् पश्यामः। सर्वेपि म्यूट कुर्वन्तु। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः। पुनर्मिलामः। नमो नमः। नमो नमः। सर्वेभ्यो नमो नमः। नमो नमः। धन्यवादः महोदय। नमो नमः। गुरुजी। आचार्य जी, कल एक मैसेज आया था कि जिन्हें अगला कंटिन्यू करना है अगले मास में जी, वो